श्री रामचंद्र विरचितम् श्री नृसिंह पंचामृत स्तोत्रम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्री नृसिंहम् अस्तौषीत् कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्री नृसिंहम् अस्तौषीत् कमलापतिम् गोविन्द केशव जनार्दन वासुदेव विश्वेश विश्वमधुसूदन विश्वरूप श्रीपद्मनाभ पुरुषोत्तम पुष्कराक्ष नारायणाच्युत नृसिंह नमो नमस्ते। देवाः समस्ताः खलु योगि मुख्याः गंधर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्यां बलं कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् पुरुषा लभन्ते तं नारसिंहं शरणं गतोऽस्मि। ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतांपतिश्च चन्द्रार्कवायुवग्निमरुद्गणाश्च त्वमेव तं त्वां सततं नमोऽस्मि। स्वप्नेऽपि नित्यं जगदामशेषं स्रष्टा च हन्ता च विभुरप्रमेयः त्राता त्वमेकं त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि। स्वप्नेऽपि नित्यं जगतामशेषं स्रष्टा च हन्ता च विभुरप्रमेयः त्राता त्वमेकं त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नतोऽस्मि। इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं हरिम्। इति श्रीरामचन्द्रविरचितं श्रीनृसिंहपञ्चामृतस्तोत्रं सम्पूर्णम्।